राजाधिराजाय प्रसन्नसाहिने नमो वै श्रवणाय कुर्महे समे कामां कामकामाय वयं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यं ॐ तत्सर्वं ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वशत्कारिस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः तन्तुरापो ज्योतेन सोपथं ब्रह्मभूर्भुवस्वरो तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् सुमुखश्चैकदन्तश्च कपिलो गजकर्णिकः लम्बोदरस्य विकटो विघ्नराजो गणाधिपः धूमकेतुः गणाध्यक्षः कालचन्द्रो गजाननः वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि ब्रह्मणेः श्रियादपि विद्यारम्भे विवाहे च विदेशे नित्यमे तथा ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते सरस्वती नमस्तुभ्यो नमस्कार చేయండి చెప్పండి అందరూ కూడా సరస్వతి నమస్తుభ్యం వరదే కామరూపిణి విద్యారంభం కరిష్యామి సిద్ధిః భవతు మే సదా పద్మపత్ర విశాలాక్షి పద్మకేసరి వర్ణిని నిత్యం